నారాయణీయం దశకం 32. పురా హయగ్రీవ మహాసురేణ షష్టాంతరాంతోద్యతకాండకల్పే నిద్రోన్ముఖ బ్రహ్మ ముఖాద్భృతేషు వేదేష్వదిత్సః కిల మత్స్యరూపం సత్యవ్రతస్య ద్రమిలాదివర్తుః నదీజలే తర్పయతస్తదానీం कराञ्जलौ स्वं ज्वलिताकृतिस्त्वम् अदृश्यथा कच्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिः स्वगेहं स्वल्पैरहोभिः कलसीं च कूपं वापीं शरच्चानशिशो विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्णो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् उद्गूर्णमानः शरणं ययौ त्वां धरां त्वदादेशकरीमवाप्तां नवरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जशाकृतिं योजनलक्षदीर्घां ददानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्कुत्या त्वत्त्वङ्गशृङ्गे तरणिं बबन्धुः आकृष्णनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यां मनुमाददानः क्रोधाद् हयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे दधानः प्रभञ्जनागारपते प्रपायाः नारायण अखिल गुरो भगवन् नमस्ते।